वापे ये च तिष्ठन्ति केचनः सर्वेऽपि भूमिपार्कः सर्वतामेनं पूजाकुमार्वेत उत्थैतानि नाग्नाद्वे विद्यारम्भवाग्मयं संग्रामे सर्वकारेषु विघ्नतश्चेजायमितवेतं देवताभ्यो नमो नमः देवदेवोत्तमा कोटिब्रह्माण्डनायक श्रीमद्महादेवताभ्यो नमो नमः यो वेदालयसुरप्रोक्तवेदान्ते प्रतिष्ठितः तस्य प्रकृतिरेतस्महेश्वरः वः तं चत्वारि वा प्रदाने तं गुणत्रयातेतः तं अस्त्रयातेतः तं देहत्रयातेतः तं कालत्रयातेतः तं मूलधारातितोष नित्यं वा तं शक्तित्रयात्मकः तराजं ब्रह्मणां ब्रह्मणस्पतः आरस्तृण्मन्नोतवेः सेतुपारे सर्वाणि रूपाणि विच्यत्यतीतः नामानि कृत्वाभिवन्यदास्ते धाता पुरस्तमुचताहारान् स्वकृमतै भवते नान्याय पन्थाय नाय विद्यते यनाय प्रजापरस्य गर्भन्तः अजायमानः बहुधा विचार ओम आशा अस्ते यजमानो वायुराशा अस्ते प्रजामन् तदग्ने देवो देवभ्यो नमः वयमग्निमारुषान् इष्टं च वेतं च उभेरं च नाद पृथिवे ॐ नमो देवताभ्यो नमः आशास्त्ययं यजमानोऽसौ आयुराशास्ते स्वप्रजामाशास्ते विश्वं प्रियमाशास्ते तदस्ते देवाराधं तदग्ने देवानाकं महिमा आसञ्चपेन् यत्र पूर्वे साध्या सन्ता ॐ विश्वकाहस्त विश्वसर्गोऽथ सवं भावभ्यां सम्भृत्यं जनं देव एकः आशास्तयं यजमानोऽसौ आयुराशास्ते यधन्नेना विश्वमाश ओम नमो देवताभ्यो नमो नमः ओम नमो गणेशाय विघ्नेश्वराय ते ओम नमो देवताभ्यो नमो नमः गणानान्त्वा गणपतिगं नमामहे कविं कवीनामुपमस्त्रवस्तमं ज्येष्ठराज राजाधिराजाय प्रसव्यासायिने नमो वयं वै श्रवणाय कुर्मः समेमं कामकामेश्वर वैङ्कराभ्यो देवताभ्यो नमः ओं स्वस्ति वृद्धा मेधामिषः वृज्ञा विद्यान्तरं च बलं वै आविश्यं तेज देवताभ्यो नमः उद्योगक्षेत्रेषु देवताभ्यः दिनदिनाभिवृद्ध्यर्थं धनकरः महालक्ष्मी महागणपते देवताभ्यो नमः नष्टार्थदेवता प्रार्थनां कल्ले शिवे द्रवार्थसाधिके शरण्ये त्र्यम्बके देवी नारायणे नमस्तुते सर्वमङ्गलदातारो पार्वती परमेश्वरौ गणेशसंयुक्तवन्देवासिद्धे रूपाभ्यां व्यादेवी सर्वमङ्गलः अयोर्मार्तं सर्वथाजयमङ्गलम् ओं श्री महादेवताभ्यो नमः ओं तदेव लक्ष्मीनन्तु देवातारः परन्तु चन्द्र परन्तु देवा लक्ष्मीपते मामे सुमूर्ते सावधाना सुमग्ने सावधानाः सुमूर्तमस्तु भ्रुवन्तो भ्रुवन्तं देवताभ्यो नमः ओं देवताभ्यो नमः शतमानं भवति शताविश्वेन्द्रं प्रतिष्ठते दीर्घायुष्मं वह देवताभ्यो नमः उत्तरोत्तरवृद्धिरस्तु मनसङ्कलार्थदेवतानुग्धार्थसिद्धिरस्तु ಸೊ ಇವತ್ತು ಗೊತ್ತಾಗಿದೆ ಚೇತನ್ ಕುಮಾರ್ ಅವರು ಆಗ್ತಾರೆ ಅಂತ ಹೇಳಿ. ಸೊ ಪಿಕ್ಚರ್ ಮುಂದಿನ ತಿಂಗಳು ಸಿಗ್ತಾ ಇದೆ. ಇದ್ರ ಬಗ್ಗೆ ಸಂಪೂರ್ಣ ಮಾಹಿತಿನ